चंडिकायै यस्य प्रभावम् अतुलं भगवान् अनंतो ब्रह्माहरश्च नहि वक्तृबलं बलं च सा चंडिका किल जगत् परिपालनाय नाशाय च शुभभयस्य मतिं करोतु। ओम मध्ये सुधाब्धि मणिमण्डप रत्नवेदी सिंहासनोपरिगता परिपीतवर्णां पीताम्बरं कनकमल्लविभूषिताङ्गीं देवीं स्मरामि हृदमुदरवैर्जिह्वाम्। ॐ ह्रीं चण्डिकायै नमः। देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियतः प्रणतात्मकं रौद्रायै नमो नित्यायै गर्यै धात्रे नमो नमः। जत्स्नायै चैन्द्ररूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणतारिद्ध्यै सिद्ध्यै कुर्म नमो नमः। नरित्वै भूभृतं लक्ष्मै सर्वाण्यै च नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै कात्यै तथैव कृष्णायै धूरयै सततं नमः। अतीशं याति रौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुवायति शवदिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनस्याभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै व्यक्तिदेव्यै नमो नमः। चितिरूपेण या कृष्णम् एतद्व्यवस्थिता जगत् नमस्तस्यै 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 नमो नमः।